पुष्पाणि गणेशाय नमः कुमाराय नमः बाहुयान्यन्त्राय चतुर्धुर्मपुष्पाणि हस्ताय नमः वित्तपन्नाय नमः बाहुयान्यन्त्राय चतुर्धुर्मपुष्पाणि योगिनी योगिनी गणेभ्यो नमः बाहुयान्यन्त्राय चतुर्धुर्मपुष्पाणि गङ्गाय नमः यमुनाय नमः बाहुयान्यन्त्राय चतुर्धुर्मपुष्पाणि उत्तरोद्वार देवताभ्यो नमः अपाहुयान्यन्त्राय चतुर्धुर्मपुष्पाणि धूपस्वादिपस्वादिपुष्पमल्यार्थे पुष्पाणि नैविद्यसंस्कारविघ्नं धर्ममुद्रामृतकृत्यमाहात्रापरिविकरणानि ॐ पूर्वसुवा उत्तरज्ञानपतायो यशमृतमैविदं स्वाहा नैविद्यन्त्यात्यपदिकं स्वाहा अपानाय स्वज्ञानाय स्वदानाय स्वाहा समानाय स्वकर्मपूर्णम आचमनीयकं सदा पुष्पाञ्जलिं गृहीत्वा ॐ पूर्वसर्वा उत्तरज्ञानपतायो नमः अभयपादपदमधुगुणभगवन्मन्त्रपुष्पाञ्जलिं समर्पयामि प्रार्थना नमस्ते नमो नमः। पुनः पश्चिमद्वारमसाद्य।